గోల్డ్, ట్రస్టెడ్ గోల్డ్ బయర్స్. మీరు తాకట్టు పెట్టిన బంగారాన్ని విడిపించి ఈ రోజు ఉన్న మార్కెట్ ధరకు కొనబడను. शैलसुते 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 शरणागत वैरि वधूवर वीरवराभयदायकरे
शिव शुम्भ निशुम्भ महाहवतर्पित भूत पिशाचरते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते सुरललनाथ तथेयि तथेयि कृताभिनयोदरनृत्यरते कुतकुकुधक्कुकुधो गणदादिकतालकुतूहलगानरते धुधुकुट धुक्कुट धिं धिमि तध्वनि धीरमृदङ्गनिनादरते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते मन्दारकल्पहरिचन्दन पारिजाता मध्ये शशाङ्कमणिमण्डितवेदि संस्थे मन्दारकल्पहरिचन्दन पारिजाता मध्ये शशाङ्कमणिमण्डितवेदि संस्थे अर्धेन्दुमौलिसुललाट षडर्थनेत्रे भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् संतुकूले दुग्धान्नपात्रभरकाञ्चन दर्विहस्ते दुग्धान्नपात्रभरकाञ्चन दर्विहस्ते भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् आले कदम्ब परिसेवित पार्श्वभागे
मुखिभिः मुकुलिताञ्जलिभिः पुरस्तात् देवि त्वदीय चरणौ शरणं प्रपद्ये देवि त्वदीय चरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् गन्धर्वदेव ऋषिनारद काशिकात्री व्यासाम्बरी सकलशोद्भव कश्यपाद्याः भक्त्या स्तुवन्ति निगमागमसूक्तमन्त्रैर् भक्त्या स्तुवन्ति निगमागमसूक्तमन्त्रैर् भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् लीलावचांसि तव देवि ऋगादिवेदा सृष्ट्यादिकर्मरचना भवदीयचेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यम् त्वत्तेजसा जगदिदं प्रतिभाति नित्यम् भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् గానం చేసినటువంటి రెండు అలవాట్ల కీర్తనలు మిగిలిన ఇప్పుడు కుమారి లావణ్య ఏ మొక్కు చిగురుతారు ఆఖరిగా చిన్నారి కళాకారులంతా కూడా బ్రహ్మ కడిగిన పాలన ఈ పాట ప్రదర్శన చేస్తారు. చిన్నారులందరినీ కూడా మీరు దయచేసి ఆశీర్వదించవలసిందిగా విజ్ఞప్తి చేస్తున్నాం. ఇప్పుడు ఏ మొక్కు చిగురుతారు లావణ్య योगिता, रम्या, फाल्गुनी, तमिल, लावण्यश्री, नेहा राज,
కోపగింజనని వచ్చి కనుపుని అనులని పింజని ఎంచినట్టు వడునా ఎన్నికలవు వరిగా धातृपूरे वसन्तम् ओङ्कारमीशं शिवमेकमीडे पूर्वोत्तरे प्रज्वलिका निधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि
पठित्वा मनुज्योतिभक्त्या फलं तदालोक्य निजं भजेच्च। नमो देवी महाविद्ये सृष्टिस्थित्यन्तकारिणि नमः कमलपत्राक्षि सर्वाधारे नमोऽस्तुते। सविस्वतैजस प्राज्ञविराट् सूत्रात्मिके नमः। नमो अव्याकृतरूपायै कूटस्थायै नमो नमः। दुर्गे सर्गादिरहिते दुष्टसंरोधनार्गले निरर्गलप्रेमगम्ये भर्गे देवी नमोऽस्तुते। श्रीमात्रे नमः। महाविद्यायै नमः। श्रीमात्रे नमः। महाविद्यायै नमः। नमः श्रीकालिके मातः। नमो नीलसरस्वती। उग्रतारे महोग्रे ते नित्यमेव नमो नमः। नमः पीताम्बरे देवी। नमस्त्रिपुरसुन्दरी। नमो भैरवि मातङ्गी धूमावति नमो नमः। छिन्नमस्ते नमस्तेऽस्तु क्षीरसागरकन्यके। नमः शाकम्भरी शिवे। नमस्ते रक्तदन्तिके। श्रीमात्रे नमः। महाविद्यायै नमः। श्रीमात्रे नमः। महाविद्यायै नमः। निशुम्भशुम्भदलनी रक्तबीजविनाशिनी धूम्रलोचननिर्नासे वृत्रासुरनिबर्हिणी। चण्डमुण्डप्रमथिनी दानवान्तकरे शिवे। नमस्ते विजये गङ्गे शारदे विकचानने। पृथ्वीरूपे दयारूपे तेजोरूपे नमो नमः। प्राणरूपे महारूपे भूतरूपे नमोऽस्तुते। श्रीमात्रे नमः। महाविद्यायै नमः। श्रीमात्रे नमः। महाविद्यायै नमः। विश्वमूर्ते दयामूर्ते धर्ममूर्ते नमो नमः। ज्योतिमूर्ते देवमूर्ते ज्ञानमूर्ते नमोऽस्तुते। गायत्री वरदे देवी सावित्री च सरस्वती। नमः स्वाहे स्वधे मातः दक्षिणे ते नमो नमः। नीति नेतीति वाक्यैः या बोध्यते सकलागमैः सर्वप्रत्यक्स्वरूपां तां भजामः परदेवतां। श्रीमात्रे नमः। महाविद्यायै नमः। श्रीमात्रे नमः। महाविद्यायै नमः।
चेष्टिता यस्मात् भ्रामरीया ततः स्मृता तस्यै देव्यै नमो नित्यं नित्यमेवा नमो नमः नमस्ते पार्श्वयोः पृष्ठे नमस्ते पुरतोऽम्बिके And for more videos, Please subscribe to iDream. Please subscribe to iDream. Please subscribe iDream. And please subscribe to iDream. For more videos, subscribe to iDream. please like, share, and subscribe to the channel. Congratulations, iDream. Subscribe to iDream. Subscribe to iDream. So, subscribe to iDream Media. iDream ki iDream team అందరికి huge congratulations. Please subscribe iDream Media. Please subscribe to iDream. Subscribe iDream. Please subscribe to iDream. iDream అంటే నా కళల ఛానల్ సబ్స్క్రైబ్ చేసుకున్న నోరు తిరుగుతలేదు మీరైతే గంట గుర్తు కొట్టండి. For more such videos, please subscribe to iDream. Subscribe to iDream. Please subscribe to iDream. Please subscribe iDream Media. Please do subscribe to iDream. Please subscribe to iDream Media. For best entertainment and information, please subscribe iDream. And don't forget to subscribe to iDream.